एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते। एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः
भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते एताः संसृतयः पुंसो गुणकर्मणि बन्धनाः येनेमे निर्जिताः सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते।